श्रीगणेशनामाष्टकम्। श्रीविष्णुरुवाच गणेशमेकदन्तं च हेरम्बं विघ्ननायकम् लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजम् नामाष्टार्तं च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परम् ज्ञानार्थवाचको घश्च नश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दप्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकखण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तम् शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णौ नमाम्यहम् विष्णुप्रसादपुष्पं च यन्मूर्तिनिमुनिदत्तकम् तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयं आविर्भूतो हराळये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभम् त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां श्रियम् महाजडः कवीन्द्रश्च विद्यावांश भवेत् ध्रुवम् इति श्रीब्रह्मवैवर्ते गणपतिखण्डे विष्णुपदिष्टं श्रीगणेशनामाष्टकम्।